प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुक्कामार्तसिद्धये प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमञ्च षष्टं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि प्रसन्ध्यं यः नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थिलभते विद्यान् धनार्तिलभते धनं पुत्रार्तिलभते पुत्रान् गतिम् गतिं जपेद्गणपतिस्तोत्रम् षड्भिर्मासै फलं लभेत् संवत्सरेण सिद्धिञ्च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः इति श्रीनारद उवाच संकष्टनाशनगणेशस्तोत्रं सम्पूर्णम् प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकं, भक्तावासं स्मरेन्नित्यम् आयुक्कामार्तसिद्धये प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तताष्टमं नवमं बालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पटे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थिलभते विद्यान् धनार्तिलभते धनं पुत्रार्तिलभते पुत्रान् मोक्षार्तिलभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैफलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः इति श्रीनारद उवाच संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्